द्वादश ज्योतिर्लिंगानि श्री गणेशाय नमः। सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम्, उज्जयिन्या महाकालम्, ओंकारं ममलेश्वरम्, परल्यां वैद्यनाथं च डाकिन्यां भीमशंकरम्, सेतुबन्धे तु रामेशं, नागेशं दारुकावने, वाराणस्यां तु विश्वेशं, त्र्यंबकं गौतमी तटे, हिमालये तु केदारं, घृस्तृणेशं शिवालये। एतानि ज्योतिर्लिंगानि सायं प्रातः पठे नरः, सप्त जन्म कृतं पापं स्मरणेन विनश्यते। इति द्वादश ज्योतिर्लिंग स्तोत्रं संपूर्णम्।